कलहे दधावति पवित्रे परिगच्छते उक्थैर्यज्ञेन वर्धते आपो वा इदं सर्वं विश्वाभूतान्यावः प्राणावावः पदवापोन्धवापो मृदवापः सम्राडापो विराडापः स्वराडापश्चन्द्रापस्यापो ज्योतिषस्यापो ज्योतिष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सु वरापवो गंगे च मने च गोदावरी सरस्वती नर्मदे सन्धकारे जलेऽस्मिन् सन्निधं गुरु कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् जातवेदसे सर्वमसो ममरापि यतो निदहाति वेदः सनः परजगदुर्गाणि विश्वानावेव सन्ध्यं गरितात्यग्निः तामग्निवह्नान् तपसात्मलङ्केन वैरोचनेन कर्मफलेन दुष्टाम् दुर्गां देवीको शरणमहं प्रपद्ये सुतरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिर्दुर्गाणि विश्वान् पूष्टवृत्रे बहुलान पूर्वे भवातोता गणया दशञ्जोः विश्वानि नो दुर्गः जातवेदः सिन्धन्ननाभातरिताजभिर्वे अग्ने अग्रवन्मनसा कृतानोऽस्माकं बोद्धुविता तनूनाम् प्रतराज भगुंसः मानमुग्रमग्निगोः वेम परमात् साधस्थात् सनः परजगदुर्गाणि विश्वाक्षावत्येवो अतिदीर्घः त्यग्निः प्रज्ञोषकमेभ्यो अध्वरेषु सनात्तहोतानव्यष्टसत्सि स्वान्ताग्ने कनकं विप्रयस्वास्मभ्यं च सौभगमागजस्व गोभिर्दष्टभयजानिषक्तन्तरेन्द्रविष्णारणसञ्चरेम नाकस्य पृष्ठभजसंवसानो वैष्णवेन् लोकयहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् शान्तं रत्नासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वक्त्रं च खड्गं परशमभयदं दक्षभागे वहान्तं नागं भाषं च घण्टां प्रलयोदवहं शान्तशुम्भामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि हर नमः पार्वतीपतये हर हर महादेव हर गोविन्द रमारमण गोविन्द लक्ष्मी रमण गोविन्द गोविन्द।